मुनित्रय प्रार्थना। येनाक्षर समाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन कौता गिरः पुंसां विमलैः शब्दवारिभिः समस्ताज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्या संप्रदाय प्रवर्तकेभ्यो मुनिभ्यो महद्भ्यो गुरुभ्यः। अस्यां कक्षायां निष्ठातकारस्य नकारादेश प्रकरणम् अनुवर्तयामः। With 8 to 56 नुद विदोन्द त्रा क्रा त्रिभ्यो अन्यतरस्याम् निष्ठातकारस्य नकारादेशः इति अनुवर्तते। अत्र इति एते नुद इन्द त्रा क्रा इति धातवः। अत्र निष्ठातकारस्य नकारादेशो भवति विकल्पेन इति सूत्रार्थः। नुद विद उन्दी त्रा क्रा त्रि इति एतेभ्यः उत्तरस्य निष्ठातकारस्य नकारादेशो भवति अन्यतरस्याम् इति वृत्तिः। एकैकं धातुम् अधिकृत्य उदाहरणं वदामः। नुद नुद प्रेरणे इति उदादि धातुः उभयपदी नुदति नुदते इति लट् रूपाणि। तस्मात् क्त नुद प्लस् क्त तकारस्य नकारादेशे नुन्नः इति रूपम्। पक्षान्तरे नुत्तः इति रूपम्। नुन्नवान् नुत्तवान् प्रेरितवान् इत्यर्थः। विद विचारणे इति धातुः एषः वृथादिगणस्थ धातुः आत्मनेपदं विन्ते इति रूपं भवति लटि। तस्मात् तप्रत्ययः विद प्लस् क्त तकारस्य नकारादेशे विन्नः इति रूपं। पक्षान्तरे वित्तः इति रूपम्। उन्दी क्लेदने क्लेदनं नाम मेकिंग इट वेट और बिकमिंग वेट। रुदादि धातवः परस्मै अनत् अनर्ति इति रूपम्। उन्द प्लस् ता। अत्र उन्द इति उपधा नकारः वर्तते। अनिदितां हल उपधायाः ग्निति इति उपधायाः नकारस्य लोपः। Then it becomes उद उद प्लस् ता तकारस्य नकारादेशे उन्नः। पक्षान्तरे उक्तः। साधारणतया अस्य धातोः उपयोगः सम्पूर्वकं भवति। सम्पूर्वकस्य समुन्नः समुत्तः इति रूपद्वयम्। समुन्नवान् समुत्तवान् इति तवतु प्रत्ययान्ते। त्रयी पालने वादि धातुः आत्मनेपदं त्रायते इति रूपम्। पालनं नाम रक्षणं। त्रयी प्लस् उक्त आदेश उपदेशे असिति इति सूत्रेण अत्र ऐकारस्य आत्वादेशः। आत्वादेशे कृते त्रा प्लस् उक्त तकारस्य नकारादेशे प्राणः इति रूपं भवति। नकारस्य णत्वं भवति रेफात् परस्य। पक्षान्तरे त्रातः इति रूपं। प्राणवान् रक्षितवान् इत्यर्थः। त्रातवान् रक्षितवान्। प्राणः त्रातः रक्षितः इत्यर्थः। घ्रा गन्धोपादने इति धातुः मेल्लिङ्ग् इत्यर्थः।
वादिगणः परस्मैपदी जिघ्रादेशः जिघ्रति इति रूपं लटि क्रा प्लस उक्ता तकारस्य नकारादेशे घ्राणः पक्षान्तरे घ्रातः घ्राणः मीन्स it was melted or घ्रातः it was melted घ्राणवान् he has melted घ्रातः घ्रातवान् श्री लज्जायां जुहोत्यादिगणः जिह्रेति परस्मैपदी श्री प्रसुप्ता तकारस्य नकारादेशे ह्रीणः नकारस्य नत्वं बिकॉज ऑफ रेफ ह्री प्रसुप्ता पक्षान्तरे ह्रीतः अत्र एतेषां धातूनां ह्री धातोः नत्वं पूर्वसूत्रैः अप्राप्तम् अत्र अप्राप्त विभाषा इति अत्र विकल्प्यते नुद विद उन्द इत्येतेषां रदाभ्यां नोनः समानपदे इति प्राप्तं रदाभ्यां निष्ठातो नः इति सूत्रेण प्राप्तं प्राप्तस्य एव विभाषा प्राप्त विभाषा अस्मिन् सूत्रे तराघ्रा इति अनयोः संयोगादेः आतो यण्वतः इति तकारस्य नकारादेशः प्राप्तः प्राप्तस्य अत्र विभाषा उच्यते प्राप्त विभाषा then an important point here विद विचारणे इति धातोः अत्र स्वीकृतं विद चत्वारः धातवः सन्ति विद इति समानरूपेण विद विचारणे इति रुधादि धातुः विन्ते इति अस्य इत्यस्य विदेरिह ग्रहणम् इष्यते अत्र अस्मिन् सूत्रे विद विचारणे इत्यस्य ग्रहणम् एकः श्लोकः वर्तते कारिका श्लोकः वेत्तेस्तु विदितो निष्ठा विद्यतेः भिन्न इष्यते विन्तेर्भिन्नश्च वित्तश्च भोगवित्तश्च विन्दते इति चतुर्णां धातूनां एकस्मिन् श्लोके अत्र तकारस्य नकारादेशः अथवा नकारादेश अभावः इत्यादिकम् अत्र उक्तम् विदज्ञाने इत्यस्य विदितः इति एतद्रूपम् इष्यते नित्ययुक्त्वात् विदितः इति भवति विदसत्तायाम् इति धातोः दिवादिगणस्य निष्ठा तकारस्य नकारादेशो भवति भिन्न इति एतद्रूपम् इष्यते एकाच उपदेशे अनुदात्तात् इति 7 to 10 सूत्रेण इट् प्रतिषेधात् विद विचारणे विन्ते इत्यस्य यथा पूर्वमुक्तं भिन्नः वित्तः इति अत्र विकल्पेन तकारस्य नकारादेशः इट् प्रतिषेधात् विद विचारणे इत्यस्य भिन्नः वित्तः सूत्रेण 7 to 10 सूत्रेण इट् प्रतिषेधात् अनेन च सूत्रेण पक्षे नत्व विधानात् विदुर् लाभे सुदादिगणः उभयपदी विन्दति विन्दते इति रूपम् अस्य धातोः भोगार्धे निष्ठा तकारस्य प्रत्यये च वित्त इति रूपं निष्ठायाम् इष्यते वित्तो भोग प्रत्यययोः इति आगामि 58 सूत्रात् निष्ठा तकारस्य नत्वाभावः निपातनात् भोगे वित्तं धनं प्रत्ययार्थे वित्तः अयं मनुष्यः वित्तः इत्युक्ते प्रतीतः वेल नोन प्रसिद्धः इत्यर्थः now we will go to the next sutram 8 to 57 न ध्या ह्या प्रु मूर्छि मदाम निष्ठातः नः इति अनुवर्तेते एतद् निषेध सूत्रं निष्ठा तकारस्य नकारादेशस्य निषेधः ध्या ह्या प्रु मूर्छि मद इति एतेषां धातुभ्यः निष्ठा तकारस्य नकारादेशः
न भवति। एकैकम् उदाहरणं स्वीकुर्मः। यै चिन्तायाम् ऐकारान्त धातुः द्वादिगणे वर्तते परस्मैपदी ध्यायति इति तद्रूपं ध्यै प्लस् क्ता इति स्थिते ध्यातः इति ध्यै इत्यस्य आदेश उपदेशे असिति इति आत्वं भवति ध्यातः सकारस्य नकारादेशः निषिद्धः इति ध्यातः। अत्र संयोगादेरातः यण्वतः इति 43 सूत्रात् अत्र सकारस्य नकारादेशः प्राप्तः तद् निषिध्यते अस्मिन् सूत्रे। ध्यातवान् ध्या प्रकथने इति धातुः पदादिधातुः परस्मैपदी ध्याति इति लट्रूपम्। यच्छ्यः ध्याय इति अर्धधातुके इति 2454 सूत्रेण तस्यापि ग्रहणम्। यच्छ्यः ध्या इति आदेशस्यापि ग्रहणम्। ध्या प्लस् उक्ता इति स्थिते सकारस्य नकारादेश निषेधे ध्यातः इति रूपम्। संयोगादेः आतः धातोः यण्वतः इति नकार आदेशः प्राप्तः तत् निषिध्यते। अत्र ध्यातवान् इति तावत् प्रत्ययान्ते पालन पूरणयोः युहोत्यादिगणः परस्मैपदी विपर्ति इति लट् रूपम्। प्लस् उक्ता अत्र उदोस्त्य पूर्वस्य ऋकारान्तस्य धातोः इति 7412 सूत्रेण अत्र उत् इति आदेशो भवति। ऋ इत्यस्य ऋकारस्य उत् इति आदेशः। हलि च हलि 642 सूत्रेण दीर्घः भवति। उ becomes ऊ and because it is coming in the place of rukara raparattvayena agacchati. Purtaha ukarah ukarah bhavati then raparatvam purtaha nakarasya nakara nishedhaha. Purtavan purtaha means he has completed it. Completed iti passive voice. Purtavan iti he has completed ityarthaha. Atrapi radabhyam nishtato naha, because ultimately this pru has become pur, so it became repantaha. So radabhyam nishtato naha iti praptasya nakarasya nishedhaha atra. Murcha iti dhatuः. Murcha moha samuchrayayoho. Moha means getting intoxicated. Samuchrayaha means elongating himself. Vadihi murchati painting ityarthe vyavahare bhavati. Vadiganaha murchati iti latrupam. Murcha iti dhatoh saprachayaha. Atra rallopaha oho iti sutrena 6421. Repat purvaha chva ityasya lopaha. So here murcha iti dhatoh repat purvaha cha tasya lopaha. So it becomes only mur plus ta. Sakarasya nakaradeshasya nishedhe murtaha iti rupam. Aditasya nisthayam net iti 7 to 16 sutrena it pratishetha. Radabhyam nishtato naha iti murcha, when it becomes a mur, it is a repantaha. Radabhyam nishtato naha iti praptasya nakaradeshasya nishedhaha atra. Murtaha murtavan iti. Madi harshe iti dhatuः divadiganaha parasmaipadi madhyati. That is, madi generally it is used in the sense of getting intoxicated. Mad plus utta it is sthite. Mad plus utta. Atra tadabhyam nishtato naha iti
तकारस्य नकारादेशे प्राप्ते तस्य निषेधात् तकारः तकारः एव तिष्ठति मत्तः मद् प्रस्तुतः मत्तः मत्त मत्तवान् इति मत्तः मीन्स् got intoxicated मत्तवान् इत्युक्ते he got intoxicated himself. Now we will go to the next sutra 8 to 58 वित्तो भोग प्रत्यययोः अत्र वित्त इति इतः पूर्वं लब्धमेव गत सूत्रे नुदविद इत्यादि सूत्रेण निष्ठातकारस्य नकारादेशः विभाषया प्राप्तम् अत्र लाभार्थे विद् प्रत्ययः अत्र अस्मिन् सूत्रे लाभार्थे विदुरु लाभे इति धातुः विन्ते इति तस्य रूपं लटि रूपं विदेर् लाभार्धादुत्तरस्य तस्य नत्व अभावः निपात्यते इति सूत्रम् कस्मिन् अर्थे निपात्यते वित्त इत्यस्य भोगार्थे प्रत्यये च भोगा मीन्स् कन्स्यूमबल कंज्यूम्ड इति प्रत्यये इत्युक्ते प्रसिद्धि विषये भोगार्थे च प्रत्यये अर्थे च वित्त इति विदेर् लाभार्थस्य उत्तरस्य तस्य नत्व अभावः निपात्यते उदाहरणं विदुरु लाभे उदादिः उभयपदी विन्दति विन्ते भोगार्थे विद प्रसुप्ता विद प्रसुप्ता वित्तः वित्तम् अथवा नपुंसकलिङ्गे वित्तम् वित्तमस्य बहु his wealth property and possessions are plenty इत्यर्थे धनमस्य बहु इत्यर्थः how this dhanam will be bhogah धनं भुज्यते एव धनं वा अथवा धनेन प्राप्त पदार्थाः वा भुज्यन्ते so this becomes भोगः धनं भुज्यते इति भोगः अधीयते भुज पालन अप्यवहारयोः इति भुज धातोः घञ् प्रत्यये भोगः भोगः मीन्स् धनम् इत्यर्थः so एतद् वित्त इत्यर्थे वित्तम् इत्यर्थे विद् धातोः तप्रत्यये वित्तम् इति रूपम् then the second meaning is pratyaya प्रत्यये प्रत्ययार्थे विद् प्रसुप्ता इति स्थिते अत्रापि तकारस्य नकारादेशस्य निषेधः वित्तः प्रयोगः वित्तः अयं मनुष्यः that means he is प्रतीतः प्रसिद्धः इत्यर्थः प्रत्ययस्य अर्थः व्याकरण परिभाषायाम् अन्यद् वर्तते तदर्थः अत्र न अनुवर्तते व्याकरण भाषायां प्रतीयते इति प्रत्ययः that which is suffixed to the dhatu or a shabda so here pratyayarthe vittaha iti a celebrity a man of renown इत्यर्थः भवति now भोग प्रत्यययोः इति उक्तं यदि भोगः अथवा प्रत्ययः इति अर्थो न भवति तत्र विद प्रसुप्ता इति स्थिते विद सत्तायां विद विचारणे इत्यस्य च अत्र तकारस्य नकारादेशो भवति एव why because it is not meaning bhoga or pratyaya so भिन्नः इति 56 सूत्रे एतत् स्पष्टीकृतम् now we will go to the next sutra 8 to 59 भित्तं शकलं भित्तम् इति निपात्यते शकलं चेत् तद् भवति शकलम् इत्यर्थे वित्तम् इति वित्तम् इति निपात्यते विद् धातोः विदारणार्थे विद् प्रसुप्ता इति स्थिते
अत्र रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति 42 सूत्रे नत्वं प्राप्तम् अत्र अस्मिन् सूत्रे तस्य अभावः निपात्यते सो पकारस्य नकारादेशे नास्ति चेत् भित्तम् इति रूपं भवति भित्तं नाम अत्र शकलम् इत्यर्थः भित्तं तिष्ठति शकलं नाम a piece of the whole is called shakalam so भित्तं तिष्ठति a piece भित्तं निपतति a piece is there इत्यर्थे भित्तं तिष्ठति भित्तं प्रपतति a piece has fallen down इत्यर्थः यत्र विदारणम् इत्यर्थः विवक्ष्यते तत्र शकलविषये भिन्नमित्येव भवति अत्र तकारस्य नकारादेशो भवति so भिन्नं means broken भित्तं means a piece so we will go to the next sutra 8 to 60 ऋणम् आधमर्ण्ये निष्ठातः नकारः आदेशः अत्र ऋणम् आधमर्ण्ये इति विभागः ऋणमिति अत्र निपात्यते कस्मिन् अर्थे ऋणम् आधमर्ण्य इत्यर्थे आधमर्ण्य मीन्स getting indebted to somebody else so ऋणमिति ऋ इति एतस्मात् धातोः उत्तरस्य निष्ठातकारस्य नकारः निपात्यते आधमर्ण्य विषये ऋ गतौ धातुः वादिगणः ऋ परस्मैपदी ऋ इत्यस्य रुच्छ आदेशः रुच्छति मीन्स टू गो टू रीच इत्यर्थः एतस्मात् वा अथवा ऋ गतिप्रापणयोः सुहोच्चादिगणः परस्मैपदी इयर्ति इति लट्रूपं टू स्प्रेड टू गो सो उभय धातोर्ग्रहणं कृतम् अत्र ऋ गतौ इत्यस्मात् वा ऋ गतिप्रापणयोः इति अस्मात् वा तप्रत्यये कृते अत्र ऋ प्रस्तुता इति स्थिते अत्र तकारस्य नकारे कृते ऋ प्रसुन्ना अत्र तकारस्य नकारादेशः कथं प्राप्तं निपातनविषयः एषः ऋ प्रसुन्ना अत्र न इत्यस्य नत्वं ऋणम् इति ऋणं मीन्स लोन ऋणं ददाति creditor gives a loan to the debtor ऋणं धारयति means the debtor owes a loan to the creditor debtor so athamarnah means the person who owes money to the creditor the debtor uttamarnah means the creditor आधमन्यार्धे ऋणं धारयति इति वाक्यम् उत्तमर्ण विषये ऋणं ददाति इति उदाहरणम् in both respects the word ऋणम् is used then आधमन्ये इति किमर्थम् उक्तं तस्य प्रयोजनं किम् इत्युक्ते ऋतं वक्ष्यामि नानृतम् इति उच्यते अत्र ऋ धातोः तप्रत्यये आधमन्यं getting loaned or getting the credit from somebody if that meaning is not there getting indebted is not there the meaning is not there then nishtha takarasya nakaradesho न भवति ऋतं वक्ष्यामि ऋतं means truth or dharma ऋतं वक्ष्यामि अनृतम् अस्माकं प्रभुत्व सर्वकारस्य ध्येयवाक्यं भवति सत्यमेव जयते नानृतम् इति साक्षात् एतद् वाक्यम् उपनिषद् वाक्यं सत्यमेव जयते नानृतम् truth only prevails not untruth इति तस्य अर्थः now
We'll go to the next sutra. Nasatta, nisatta, anutta, praturta, turta, भूर्तानि छन्दसि छन्दसि विषये एते शब्दाः निपात्यन्ते नसत्त निषत्त अनुत्त पूर्तत पूर्तर्त प्रतुर्त प्रतुर्त प्रतूर्त सूर्त भूर्त इत्येतानि छन्दसि विषये निपात्यन्ते. Take up the prakriya of each word. Nasatta, nai purvaka tader dhatoho. Na plus sad. Sada iti dhatuhu visharana gati avasadhanesu. Tasmat taprachaya. Atra natva bhavaha nipachyate. So, na tad prasutta. Nayaha nakara lopaha bhavati. A. Na becomes a. Asattaha iti rupam bhavati. Kintu Veda bhashayam nasatta eva nipachyate. Nasatta manjasa Veda bhashayam loke nasannam Nishtatakarasya nakaradesho bhavati. The second word is nisatta. Nipurvaka sadadhatu. Tasmat taprachaya. Nisattaha. Rupam bhavati. Ni pesu sad. Tasmat ta. So, takarasya nakaradesha abhavaha. Then, nisatta iti bhavati. इनको होइति सूत्रेण सकारस्य सकारादेशः आदेश प्रत्ययो होइति निषत्तः वेद भाषायां निषत्तः लोक भाषायां निषण्णः एव भवति नकारस्य नकारादेशो भवति लोक प्रयोगे निषण्णः then this nakara will become nakara निषण्णः इति रूपं भवति. Then the third word is anutta. This is emanating from dhatu undi kledane. Nai purvasya undi kledane iti dhatoh saprachayah. Na plus und plus utta. Na ityasya abhavati vipasa visayah. A plus und plus utta. Then it becomes anutta. Anuttama te Maghavan iti Rugveda Vakyam. Anunasika lopaha anudhitam hala upadhayah niti iti bhashayam anunnam iti bhavati. The next word is praturta. Prapurvaka paratehe dhatoho athava prapurvaka turbi dhatorva. Turbi himsardha dhatuhu. Twara iti sambhramaardhaka dhatuhu. Twarate iti tatra rupam. Himsardhe turvati iti rupam. We can take both the dhatus here. Then pra plus twar plus utta. Samprasaranam bhavati. Ishtat takare kiti atra twarrichasya samprasarane swakarasya utvam. Then halicha iti dirgha. Praturtam iti rupam bhavati. Praturtam. Praturtam vajin iti Taittiriya Samhitayam Vakyam. Bhashayam praturnameva bhavati. Takarasya nakaradesho bhavati. And the another word is purta. Puru gatau. Etasya utvam nipatyate atra. Pru becomes su. Purta gavaha. Atra purta plus nishta takarasya purtaha. Purta gavaha. Atra nishta takarasya nakaradesho na bhavati. Veda bhashayam. Loka bhashayam putaha gavaha iti. The
Final word is Guri Udyamane. सुदादिगणः गुरते इति रूपं तस्मात् तप्रत्ययः नत्वा भावो निपात्यते गूर्ता अमृतस्य वाजनेय संहितायां 634 सूत्रं भाषायां गूर्णम् इति तकारस्य नकारादेशो भवति। एतावता सूत्रेण इष्टा तकारस्य आदेशानां प्रकरणं समाप्तम्। Now we will go to the next prakaranam, Kutva prakaranam we will take up. Then let us see the first sutram there, 8262. Pin pratyayasya kuhu padasya iti adhikrutam. Atra pin pratyayasya इति क्विन् प्रत्ययः इति बहुव्रीहि समासः। क्विन् प्रत्ययः अन्ते यस्य इति अर्थः। क्विन् प्रत्ययस्य सर्वत्र पदान्ते कुत्वम् इष्यते इति सूत्रार्थः। क्विन् प्रत्ययस्य पदं क्विन् प्रत्ययस्य कुहु इति सूत्रस्य अर्थः क्विन् प्रत्ययान्त शब्दस्य सर्वत्रापि पदान्ते पदान्तस्य अक्षरस्य उत्वं भवति, कवर्ग आदेशो भवति। अलो अन्त्यस्य इति कवर्गादेशो भवति। Let us take up an example. क्विन् प्रत्ययान्तस्य example. भूतम् इति उपपदे कृष् संस्पर्शने इति धातुः कृष्यति धातुः सुदादिगणे वर्तते परस्मैपदी कृष्यति इति रूपम् तस्मात् क्विन् प्रत्ययः केन सूत्रेण क्विन् प्रत्ययो भवति 3258 सूत्रेण कुशो अनुदगे इति सूत्रेण क्विन् प्रत्ययो भवति तो ग्रूता कृष् प्लस क्विन् क्विन् सर्वलोपी समास सर्वलोपी प्रत्ययः तो ग्रूत कृष् इति अत्र अन्त्यस्य अक्षरस्य शकारस्य कुत्वं भवति। कुत्वं मीन्स् कवर्गः। शकारः खर् प्रत्याहारे वर्तते। तस्य विवार श्वास अघोष प्रयत्नाः बाह्याः तेन प्रयत्नतुल्यत्वेन कवर्गस्य खकारः आदेशः भवति। कृतस्पृक् भवति। तत्र पदस्य जलां जशो अन्ते इति पदस्य अन्ते जस्त्वं भवति। कृतस्पृक् इति जस्त्वेन ग भवति। कृतस्पृग् वा अवसाने इति चर्त्वं भवति। कृतस्पृक् घृतस्पृक् इति क्विन् प्रत्ययान्तः कुत्वेन घृतस्पृक् इति रूपं लब्धम्। एवमेव फलं स्पृशति इत्यर्थे फलस्पृक् मन्त्रेण स्पृशति इत्यर्थे मन्त्रस्पृक् अत्र सूत्रस्य रचनं क्विन् प्रत्ययस्य कुहु इति कृतं। क्विनः कुहु इति वक्तव्ये प्रत्ययग्रहणं बहुव्रीहि ज्ञापनार्थं क्विन् प्रत्ययो यस्माद् विहितः तस्माद् अन्यस्मिन्नपि प्रत्यये कुत्वं यदा स्यात् इत्यर्थः। उदाहरणं वैदिक प्रयोगः उदाक्रियते मानो अस्राक् इति वैदिक प्रयोगः। अत्रापि सृजि धातोः लुङ् लकार प्रयोगः अडागमः सृजि सिच्चि प्लस क्विन् सिचि वृद्धिः परस्मैपदेषु इति अत्र सृजि स्राज्य भवति। स्राज्य तस्य क्विन् प्रत्ययान्ते कुत्वं
अस्राक् इति रूपं भवति। अस्राग् इत्यस्य कुत्वे अस्राग् भवति, वा अवसाने इति चर्त्वं भवति अस्राक्। तो अस्राग् इति वैदिकप्रयोगः, मानो अरस्राक् इति वैदिकप्रयोगकारणतः अडागमः माङ् योगे अपि न माङ् योगे इति 6474 सूत्रेण न प्रवर्तते। तत् सूत्रम् अत्र न प्रवर्तते। बहुलं छन्दसि 6475 सूत्रेण उक्तत्वात् अडागम निषेधो न भवति। अत्र मानो अस्राक् इति रूपं भवति। एवं दृशि धातोः मानो अद्राक् एतदपि वैदिकप्रयोगः। दृशि धातोः लुङ् वैदिकप्रयोगत्वकारणेन बहुलं छन्दसि इति ईडागमश्च न भवति। अत्र अस्ति शुचो अपृक्ते इति प्राप्तस्य ईडागमस्यापि अत्र न भवति, बिकास् आफ् छन्दसि बहुलं। तथा दृश्य प्लस् क्विन् अत्र कुत्वं भवति, दृक् भवति। पदत्वेन दृक् इति पदत्वं प्रथमा विभक्तौ एकवचनं दृक्, भ्याम् इति प्रत्यये परे दृग्भ्यां जस्त्वं भवति। बिस् इति प्रयोगे दृग्भिः इति रूपं भवति। रज्जुं सृजति इत्यर्थे रज्जु इति उपपदे सृज् धातोः विप्रत्ययः। अनेन अत्रापि कुत्वेन प्राप्तव्यं, परन्तु अत्र व्यवस्थित विभाषया तद् न भवति। तो रज्जु प्लस सृज् इति स्थिते तस्मात् विप्रत्यये कृते अत्र जकारस्य कुत्वं न भवति। व्यवस्थित विभाषया अत्र रज्जु सृक् प्लस पिप् सर्वलोपि रज्जु सृज् इति स्थिते अत्र जकारस्य जस्त्वं भवति। देन् इट बिकम्स डकार रज्जु सृड् चर्त्वं भवति वा अवसाने इति धातु इति सूत्रेण रज्जु सृक् इति रूपं भवति। रज्जु सृक् भ्याम् इति प्रत्यये परे रज्जु सृड्भ्यां कुत्वं न भवति। Then we'll go to the next sutram, 8263. Naser 63 सूत्रम् उः पदस्य इति अनुवर्तते। कुत्वं भवति इति पदस्य कुत्वं भवति। नसेः नसिति धातुः नसेः पदस्य वा कवर्गादेशो भवति, विकल्पेन कवर्गादेशो भवति। सा वै जीवन गाहुतिः, सा वै जीवन दाहुतिः इति विकल्पेन प्रयोगः। प्रक्रियां पश्यामः। जीव इति उपपदात् नस्य धातु नश अदर्शने दिवादिः परस्मैपदी नश्यति लट्रूपं तद् धातोः संपदादिभ्यः क्व्यप् क्विप् 3394 सूत्रेण जीव नश् प्लस क्विप् भावे क्विप् क्विप् सर्वलोपी प्रत्ययः जीव नश् इति रूपं भवति। पदस्य अनन्त्यस्य चकारस्य कुत्वं भवति। पदस्य अन्त्यस्य चकारस्य कुत्वं प्रकृतसूत्रेण। तो चकारस्य कुत्वे कृते खकारो भवति। महाप्राणत्वेन जीवनक् इति रूपं भवति। तस्मात् जस्त्वं
झलो यस् अन्ते इति सूत्रेण जीव न जीव नग इति भवति। बा अवसाने इति चर्त्वं जीवनक् जीवनक् प्लस आहुति इति वाक्ये जीवनगाहुतिः कुत्वपक्षे प्रयोगः जीवनगाहुतिः पक्षान्तरे अकुत्वपक्षे प्रश्चादिसूत्रेण तत्त्वं भवति। तत्त्वं तत्त्वे भवति चेत् जीवनष् भवति। प्रश्च प्रश्च सृज मृज यज राज शसां सहा इति सूत्रेण तत्त्वं भवति। जीवनष् सकारस्य सकारादेशो भवति जीवनष् इति। तस्मात् पदस्य अन्ते जस्त्वं जीवनड् इति भवति। जीवनड् आहुतिः जीवनडाहुतिः सन्धौ जीवनडाहुतिः इति भवति। एतत् अकुत्वपक्षे प्रयोगः कुत्वपक्षे जीवनगाहुतिः। Now we will take up the next सूत्रम्। मो नो धातोः पदस्य इति अधिकारसूत्रम्। अन्धिविभागः मह नः धातोः। मह means first maha is that visarga is षष्ठी विभक्ति मकारस्य मकारान्तस्य। नः इति प्रथमा विभक्ति नकारादेशः मकारान्तस्य नकारादेशः इति अर्थो भवति। वृत्तिः मकारान्तस्य धातोः पदस्य नकारादेशो भवति। मकारान्त धातुः उदाहरणत्वेन स्वीकरणीयं भवति। शम् उपशमे दिवादिगणः परस्मैपदी शाम्यति इति रूपं भवति। शाम्यति means it gets cooled, it gets calmed like that. तस्मात् क्विप् प्रत्ययः। then शम् प्लस क्विप् इति स्थिते अनुनासिकस्य द्विझलोः नीति इति 6-4-15 सूत्रेण उपधा दीर्घो भवति। so here शाम् इति भवति। प्रपूर्वक शम् प्लस क्विप् प्रशाम् इति पदति इति रूपं भवति। पदस्य मकारस्य प्रकृतसूत्रेण नकारादेशः प्रशान् इति रूपं भवति। प्रशान् मीन्स प्रशान्तः, a person who is calmed down, a calm person इत्यर्थः। अत्र प्रशान् इत्यस्य नलोपः प्रातिपदिकान्तस्य इति नकारस्य लोपः अत्र भवितुम् अर्हति। किन्तु नकारस्य लोपे कर्तव्ये प्रकृतसूत्रस्य असिद्धत्वात् नलोपः न भवति। त्रिपद्यां पूर्वत्र परम् असिद्धम् इति सूत्रेण। एवमेव another मकारान्त धातु will take up for example प्रपूर्वक तमु तमु आकांक्षायां दिवादि धातुः परस्मैपदी साम्यति इति रूपं भवति। प्रथम प्लस क्विप् सर्वलोपी प्रत्ययः प्रथम then अनुनासिकस्य द्विझलोः निति इति उपधा दीर्घः प्रताम् इति रूपं मकारस्य प्रकृतसूत्रेण नकारे कृते इति रूपं भवति। प्रतान् इत्युक्ते आकांक्षावान् इत्यर्थः। आकांक्षा तस्य अस्ति इति अर्थः। then here महा इति किं मकारान्तस्य धातोः पदस्य मकारस्य नत्वं भवति इत्युक्तं। why what is the प्रयोजनम् of that? so मकारान्तस्य धातोरेव एतद् सूत्रं वर्तते। so दकारान्त धातुः विद् विदिर् विदारणे इति धातुः। तस्मात् विप्रत्यये तत्र दकारस्य नकारादेशो न भवति, वित् एव भवति। छिदिर्
छिदिर्द्वैधीकरणे इत्यस्यापि छिद् इति रूपं भवति। धातो इति उक्तं। What is the प्रयोजनम् of that धातोः? अत्र धातु भिन्ने यत्र मकारः अन्ते वर्तते तस्य मकारस्य नकारादेशः न भवति इति वक्तुमेव एतद् प्रत्युदाहरणम्। इदम् इति इदम् इति सर्वनाम शब्दस्य प्रथमा एकवचनं तत्र मकारस्य नकारादेशो न भवति। किम् इति सर्वनामस्य मकारान्त सर्वनामं तस्यापि मकारस्य नकारः न भवति। पदस्य इत्येव एतत् कार्यं पदस्य इत्येव यत्र पदं नास्ति मकारः पदान्ते यत्र नास्ति तस्य नकारादेशो न भवति। उदाहरणं प्रतान् इति प्रथमाविभक्ति एकवचने रूपम् उक्तं। प्रथमाविभक्ति द्विवचने प्रतां प्लस औ इति भवति। अत्र प्रतां शब्दः पदं नास्ति बिकास् सुप्तिगन्तं पदम् उच्यते। तो तत्र प्रताम् इति अपदस्य मकारस्य नकारादेशो न भवति। प्रतामौ प्रतान् प्रतामौ प्रतामः एवमेव प्रशान् प्रशामौ प्रशामः प्रशामौ इति प्रशां प्लस औ प्रशाम् इति तत्र पदं नास्ति सुप्तिगन्तं पदम् इत्युक्तत्वात् तो मकारस्य नकारादेशो न भवति। प्रशामौ प्रशामः। Another sutram will take up 8265 मोश्च मोनो धातोः इति अनुवर्तते मकारस्य नकारादेशो भवति। तो मोश्च इति वृत्ति मकार वकारयोश्च परतः वोः इति मकार वकारयोः परतः मकारान्तस्य धातोः नकारादेशो भवति। एतद् वृत्ति we have to take it very seriously because the धातु is मकारान्तः तस्य नकारादेशो भवति। but the धातु स्वरूपम् एवं भवेत् मकारं मकारः अन्ते भवेत् तत् पूर्वं मकारो वा वकारो वा भवेत्। वोः इति पूर्व अक्षराणि मकार वकारयोः मकार वकारयोश्च परतः मकारान्तस्य धातोः नकारादेशो भवति इति वृत्तिवाक्यम्। We will take up some examples. गम् इति धातुः गम्लु गतौ तस्मात् लङ्। We want मकार वकार आदि परिचयाः। तो उत्तम पुरुष बहुवचनं we have to take. अत्र बहुलं छन्दसि इति शपो लुक् भवति अडागमः लङ्लकारे गम् प्लस् मस् मस् इति उत्तम पुरुष बहुवचन प्रत्ययः। अगम प्लस मस् इति स्थिते अत्र गम धातुः मकारान्त धातुः मस् इति मकार मकार मकारमारभ्य एव प्रत्ययो भवति। अगम प्लस मस् धातोः मकारस्य नकारादेशो भवति। अगन्म अगन्म अत्र मस् इत्यस्य स उत्तमस्य इति 3-4-96 सूत्रेण सकारलोपः। तो अगन्म इति रूपं भवति। अत्र मस् इत्यस्मिन् मकारः। तो दट् मकार will be अगन्म। तत्पूर्वस्य मकारस्य धातोः मकारस्य नकारादेशः। द्विवचने अगम प्लस वस् इति स्थिते अत्र दिस् इस् वस् वकारात् आरभ्यते प्रत्ययः अगन्वा इति रूपं भवति। एतत् छन्दसि प्रयोगः। गम प्लस लिट् क्वसुः इति सूत्रेण लिटः वसु इति आदेशः। तो द्वित्वं लिटि धातोरनभ्यासस्य इति द्वित्वं 618 सूत्रेण
गम गम प्लस वस् लिटः क्वसु आदेशः गम गम वस्. सो हियर अभ्यासः गम तस्य अभ्यासकार्याणि भवन्ति. हलादिशेषः ग then kuhos chuhu iti becomes ja. So gum becomes ja. Gum plus vas makara dhatoh makarasya nakaradesha jaganvas iti रूपं भवति. जगन्वस् इत्यस्य प्रथमपुरुष एकवचने जगन्वान् इति रूपम्. वेदे प्रयोगः छन्दसि उभयथा इति 3417 सूत्रेण अत्र सार्वधातुकं न भवति. Now we will go to the next sutra 8 to 66. सा सजुषो रुः पदस्य इति अनुवर्तते. अत्र सन्धि विभागः क्रियते. सा सजुषोः अत्र शब्दद्वयं वर्तते. सा इत्युक्ते सकारान्तस्य, सजुस् इत्युक्ते सजुषित्यस्य शब्दः एव सजुस्. तो तस्य तयोः रुः भवति. सकारान्तस्यापि ऋत्वादेशो भवति. सकारान्तस्य पदस्य सजुस् इत्येतस्य च रुः भवति. अलो अन्त्यस्य इति सूत्रेण अन्त्यस्य सकारस्य ऋत्वम्, अन्त्यस्य सजुस् इत्यत्र अन्त्यस्य सकारस्य ऋत्वम्. रुः इति प्रत्ययस्य नाम. तस्मिन् प्रत्यये उकारः इत्. रु मीन्स् रेफः इत्येव प्रत्ययस्य निजरूपं रेफः इति. सकारान्तस्य उदाहरणं स्वीकुर्मः. अग्निशब्दः इकारान्त पुल्लिङ्ग अग्निशब्दः प्रथमा विभक्ति एकवचने अग्नि प्लस सु इति स्थिते अग्निस्. अत्र सकारस्य ऋत्वम् अग्निर् भवति. अग्निर् प्लस अत्र अग्निरत्र. उकारान्त वायुशब्दः प्रथमा विभक्ति एकवचनं वायुस्. अत्र अंत्यस्य सकारस्य ऋत्वादेशः वायुरत्र. सजुत् शब्दस्य रूप प्रक्रिया जुषी प्रीति सेवनयोः इति. उदादि धातुः आत्मनेपदं जुषते. जुषते मीन्स प्रीत्यर्थे or सेवार्थे, to endear oneself to or to serve the other. सह जुषते इति सह इति पूर्वपदे उपपदेन जुषते इति धातोः क्विप् प्रत्ययः उपपदसमासः. सहस्य स संज्ञायां 6378 सूत्रेण सह शब्दस्य स आदेशो भवति. तो सह प्लस जुस् इति स्थिते सहस्य सादेशे सजुस् इति रूपं भवति. अत्र सकारस्य ऋत्वं सजुर् इति भवति. एतद् ऋत्वम् अस्ति इति कृत्वा रोरुपधायाः दीर्घ इकः इति 8276 सूत्रेण उपधायाः दीर्घो भवति. तो सजुर् becomes सजूर्. सजूर् ऋतुभिः, सजूर् देवेभिः. एतद् द्वयोपि वेदवाक्ये सजूर् ऋतुभिः इति मैत्रेयी संहितायां 281, सजूर् देवेभिः इति 734-15 ऋग्वेदसूत्रम्. अत्र देवेभिः इति प्रयोगः देवस्य अकारान्तस्य बहु छन्दसि बहुलत्वेन देवेभिः इति भवति. सजुषः ग्रहणम्. अत्र सजुष्ग्रहणं किमर्थं कृतं? सकारान्तस्य पदत्वेन सहितं सजुस् इति शब्दस्य ग्रहणं कृतम्. अत्र असकारान्तार्थं प्रयोगः इति. तो
अत्र सजुशब्दस्य ग्रहणत्वेन किं विज्ञायते? सजुशब्दस्य एते एतस्य सूत्रस्य अभावे ऋत्वं न भवति। जलां जशो अन्ते इति 8239 सूत्रेण जस्त्वस्य जस्त्वं प्राप्तं भवति। तस्य जस्त्वस्य अपवादे एव अत्र ऋत्वम्। Now the next sutra is Chandasi Eva 8267. We will not take up here. So the next sutram Ahaniti Tasma Sutram Arabhya Anantara Kachayam Pathyate. Now Patasya Samapti Shanti Mantrena Om Sahana Vavatu Sahanau Bhunaktu सह वीर्यं करवामहे तेजस्विनावधीतमस्तु मा विद्विषावहै।